श्रीयमाष्टकम् तपसा धर्ममाराध्य पयहारे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य दक्षिणः अतो यन्नाम शमनम् इति तं प्रणमाम्यहम्। येनानन्तश्च कृतो विश्वे सर्वेषां जीविनां परं कर्मानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्डय पापिनं शुद्धिहेतवे नमामि तं दण्डधरं यशशास्ता सर्वजीवनं। विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। सविब्रह्मणिष्ठो यः संयमी सन्देव महादेव तपः जीवनं कर्मफलदः तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनं क्लेशदो नित्यं पुण्यमित्रं नमाम्यहम्। यज्जन्म ब्राह्मणोंशेन ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परमं ब्रह्म तमीशं प्रणमाम्यहम्। यमाष्टकमिदं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् विमुच्यते। तपसा धर्ममाराध्य पयहारे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य दक्षिणः अतो यन्नाम शमनम् इति तं प्रणमाम्यहम्। येनानन्तश्च कृतो विश्वे सर्वेषां जीविनां परं कर्मानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्डय पापिनं शुद्धिहेतवे नमामि तं दण्डधरं यशशास्ता सर्वजीवनं। विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। सविब्रह्मणिष्ठो यः संयमी सन्देव महादेव तपः जीवनं कर्मफलदः तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनं क्लेशदो नित्यं पुण्यमित्रं नमाम्यहम्। यज्जन्म ब्राह्मणोंशेन ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परमं ब्रह्म तमीशं प्रणमाम्यहम्। यमाष्टकमिदं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् विमुच्यते। तपसा धर्ममाराध्य पयहारे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य दक्षिणः अतो यन्नाम शमनम् इति तं प्रणमाम्यहम्। येनानन्तश्च कृतो विश्वे सर्वेषां जीविनां परं कर्मानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्डय पापिनं शुद्धिहेतवे नमामि तं दण्डधरं यशशास्ता सर्वजीवनं। विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। सविब्रह्मणिष्ठो यः संयमी सन्देव महादेव तपः जीवनं कर्मफलदः तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनं क्लेशदो नित्यं पुण्यमित्रं नमाम्यहम्। यज्जन्म ब्राह्मणोंशेन ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परमं ब्रह्म तमीशं प्रणमाम्यहम्। यमाष्टकमिदं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् विमुच्यते।
तपसा धर्ममाराध्य पयहारे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम् समता सर्वभूतेषु यस्य सर्वस्य दक्षिणः अतो यन्नाम शमनम् इति तं प्रणमाम्यहम् येनानन्तश्च कृतो विश्वे सर्वेषां जीविनां परं कर्मानुरूपं कालेन तं कृतान्तं नमाम्यहम् बिभर्ति दण्डं दण्डय पापिनं शुद्धिहेतवे नमामि तं दण्डधरं यशशास्ता सर्वजीवनं विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम् सविब्रह्मणिष्ठो यः संयमी सन्देव महादेव तपः जीवनं कर्मफलदः तं यमं प्रणमाम्यहम् स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनं क्लेशदो नित्यं पुण्यमित्रं नमाम्यहम् यज्जन्म ब्राह्मणोंशेन ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परमं ब्रह्म तमीशं प्रणमाम्यहम् यमाष्टकमिदं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् विमुच्यते तपसा धर्ममाराध्य पयहारे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम् समता सर्वभूतेषु यस्य सर्वस्य दक्षिणः अतो यन्नाम शमनम् इति तं प्रणमाम्यहम् येनानन्तश्च कृतो विश्वे सर्वेषां जीविनां परं कर्मानुरूपं कालेन तं कृतान्तं नमाम्यहम् बिभर्ति दण्डं दण्डय पापिनं शुद्धिहेतवे नमामि तं दण्डधरं यशशास्ता सर्वजीवनं विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम् सविब्रह्मणिष्ठो यः संयमी सन्देव महादेव तपः जीवनं कर्मफलदः तं यमं प्रणमाम्यहम् स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनं क्लेशदो नित्यं पुण्यमित्रं नमाम्यहम् यज्जन्म ब्राह्मणोंशेन ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परमं ब्रह्म तमीशं प्रणमाम्यहम् यमाष्टकमिदं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् विमुच्यते तपसा धर्ममाराध्य पयहारे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम् समता सर्वभूतेषु यस्य सर्वस्य दक्षिणः अतो यन्नाम शमनम् इति तं प्रणमाम्यहम् येनानन्तश्च कृतो विश्वे सर्वेषां जीविनां परं कर्मानुरूपं कालेन तं कृतान्तं नमाम्यहम् बिभर्ति दण्डं दण्डय पापिनं शुद्धिहेतवे नमामि तं दण्डधरं यशशास्ता सर्वजीवनं विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम् सविब्रह्मणिष्ठो यः संयमी सन्देव महादेव तपः जीवनं कर्मफलदः तं यमं प्रणमाम्यहम् स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनं क्लेशदो नित्यं पुण्यमित्रं नमाम्यहम् यज्जन्म ब्राह्मणोंशेन ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परमं ब्रह्म तमीशं प्रणमाम्यहम् यमाष्टकमिदं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् विमुच्यते तपसा धर्ममाराध्य
पयहारे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम् समता सर्वभूतेषु यस्य सर्वस्य दक्षिणः अतो यन्नाम शमनम् इति तं प्रणमाम्यहम् येनानन्तश्च कृतो विश्वे सर्वेषां जीविनां परं कर्मानुरूपं कालेन तं कृतान्तं नमाम्यहम् बिभर्ति दण्डं दण्डय पापिनं शुद्धिहेतवे नमामि तं दण्डधरं यशशास्ता सर्वजीवनं विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम् सविब्रह्मणिष्ठो यः संयमी सन्देव महादेव तपः जीवनं कर्मफलदः तं यमं प्रणमाम्यहम् स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनं क्लेशदो नित्यं पुण्यमित्रं नमाम्यहम् यज्जन्म ब्राह्मणोंशेन ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परमं ब्रह्म तमीशं प्रणमाम्यहम् यमाष्टकमिदं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् विमुच्यते तपसा धर्ममाराध्य पयहारे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम् समता सर्वभूतेषु यस्य सर्वस्य दक्षिणः अतो यन्नाम शमनम् इति तं प्रणमाम्यहम् येनानन्तश्च कृतो विश्वे सर्वेषां जीविनां परं कर्मानुरूपं कालेन तं कृतान्तं नमाम्यहम् बिभर्ति दण्डं दण्डय पापिनं शुद्धिहेतवे नमामि तं दण्डधरं यशशास्ता सर्वजीवनं विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम् सविब्रह्मणिष्ठो यः संयमी सन्देव महादेव तपः जीवनं कर्मफलदः तं यमं प्रणमाम्यहम् स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनं क्लेशदो नित्यं पुण्यमित्रं नमाम्यहम् यज्जन्म ब्राह्मणोंशेन ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परमं ब्रह्म तमीशं प्रणमाम्यहम् यमाष्टकमिदं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् विमुच्यते तपसा धर्ममाराध्य पयहारे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम् समता सर्वभूतेषु यस्य सर्वस्य दक्षिणः अतो यन्नाम शमनम् इति तं प्रणमाम्यहम् येनानन्तश्च कृतो विश्वे सर्वेषां जीविनां परं कर्मानुरूपं कालेन तं कृतान्तं नमाम्यहम् बिभर्ति दण्डं दण्डय पापिनं शुद्धिहेतवे नमामि तं दण्डधरं यशशास्ता सर्वजीवनं विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम् सविब्रह्मणिष्ठो यः संयमी सन्देव महादेव तपः जीवनं कर्मफलदः तं यमं प्रणमाम्यहम् स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनं क्लेशदो नित्यं पुण्यमित्रं नमाम्यहम् यज्जन्म ब्राह्मणोंशेन ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परमं ब्रह्म तमीशं प्रणमाम्यहम् यमाष्टकमिदं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् विमुच्यते तपसा धर्ममाराध्य पयहारे भास्करः पुरा
धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहं समता सर्वभूतेषु यस्य सर्वस्य दक्षिणः अतो यन्नाम शमनम् इति तं प्रणमाम्यहं येनानन्तश्च कृतो विश्वे सर्वेषां जीविनां परं कर्मानुरूपं कालेन तं कृतान्तं नमाम्यहं बिभर्ति दण्डं दण्डय पापिनं शुद्धिहेतवे नमामि तं दण्डधरं यशशास्ता सर्वजीवनं विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहं सविब्रह्मणिष्ठो यः संयमी सन्देव महादेव तपः जीवनं कर्मफलदः तं यमं प्रणमाम्यहं स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनं क्लेशदो नित्यं पुण्यमित्रं नमाम्यहं यज्जन्म ब्राह्मणोंशेन ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परमं ब्रह्म तमीशं प्रणमाम्यहं यमाष्टकमिदं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् विमुच्यते तपसा धर्ममाराध्य पयहारे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहं समता सर्वभूतेषु यस्य सर्वस्य दक्षिणः अतो यन्नाम शमनम् इति तं प्रणमाम्यहं येनानन्तश्च कृतो विश्वे सर्वेषां जीविनां परं कर्मानुरूपं कालेन तं कृतान्तं नमाम्यहं बिभर्ति दण्डं दण्डय पापिनं शुद्धिहेतवे नमामि तं दण्डधरं यशशास्ता सर्वजीवनं विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहं सविब्रह्मणिष्ठो यः संयमी सन्देव महादेव तपः जीवनं कर्मफलदः तं यमं प्रणमाम्यहं स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनं क्लेशदो नित्यं पुण्यमित्रं नमाम्यहं यज्जन्म ब्राह्मणोंशेन ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परमं ब्रह्म तमीशं प्रणमाम्यहं यमाष्टकमिदं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् विमुच्यते तपसा धर्ममाराध्य पयहारे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहं समता सर्वभूतेषु यस्य सर्वस्य दक्षिणः अतो यन्नाम शमनम् इति तं प्रणमाम्यहं येनानन्तश्च कृतो विश्वे सर्वेषां जीविनां परं कर्मानुरूपं कालेन तं कृतान्तं नमाम्यहं बिभर्ति दण्डं दण्डय पापिनं शुद्धिहेतवे नमामि तं दण्डधरं यशशास्ता सर्वजीवनं विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहं सविब्रह्मणिष्ठो यः संयमी सन्देव महादेव तपः जीवनं कर्मफलदः तं यमं प्रणमाम्यहं स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनं क्लेशदो नित्यं पुण्यमित्रं नमाम्यहं यज्जन्म ब्राह्मणोंशेन ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परमं ब्रह्म तमीशं प्रणमाम्यहं यमाष्टकमिदं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् विमुच्यते तपसा धर्ममाराध्य पयहारे भास्करः पुरा धर्मं सूर्यः सुतं प्राप
धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य दक्षिणः अतो यन्नाम शमनम् इति तं प्रणमाम्यहम्। येनानन्तश्च कृतो विश्वे सर्वेषां जीविनां परं कर्मानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्डय पापिनं शुद्धिहेतवे नमामि तं दण्डधरं यशशास्ता सर्वजीवनं। विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। सविब्रह्मणिष्ठो यः संयमी सन्देव महादेव तपः जीवनं कर्मफलदः तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनं क्लेशदो नित्यं पुण्यमित्रं नमाम्यहम्। यज्जन्म ब्राह्मणोंशेन ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परमं ब्रह्म तमीशं प्रणमाम्यहम्। यमाष्टकमिदं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् विमुच्यते। तपसा धर्ममाराध्य पयहारे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य दक्षिणः अतो यन्नाम शमनम् इति तं प्रणमाम्यहम्। येनानन्तश्च कृतो विश्वे सर्वेषां जीविनां परं कर्मानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्डय पापिनं शुद्धिहेतवे नमामि तं दण्डधरं यशशास्ता सर्वजीवनं। विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। सविब्रह्मणिष्ठो यः संयमी सन्देव महादेव तपः जीवनं कर्मफलदः तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनं क्लेशदो नित्यं पुण्यमित्रं नमाम्यहम्। यज्जन्म ब्राह्मणोंशेन ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परमं ब्रह्म तमीशं प्रणमाम्यहम्। यमाष्टकमिदं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् विमुच्यते। तपसा धर्ममाराध्य पयहारे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य दक्षिणः अतो यन्नाम शमनम् इति तं प्रणमाम्यहम्। येनानन्तश्च कृतो विश्वे सर्वेषां जीविनां परं कर्मानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्डय पापिनं शुद्धिहेतवे नमामि तं दण्डधरं यशशास्ता सर्वजीवनं। विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। सविब्रह्मणिष्ठो यः संयमी सन्देव महादेव तपः जीवनं कर्मफलदः तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनं क्लेशदो नित्यं पुण्यमित्रं नमाम्यहम्। यज्जन्म ब्राह्मणोंशेन ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परमं ब्रह्म तमीशं प्रणमाम्यहम्। यमाष्टकमिदं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् विमुच्यते। तपसा धर्ममाराध्य पयहारे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्।
समता सर्वभूतेषु यस्य सर्वस्य दक्षिणः अतो यन्नाम शमनम् इति तं प्रणमाम्यहम्। येनानन्तश्चक्रतो विश्वे सर्वेषां जीविनां परं कर्मानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्डय पापिनं शुद्धिहेतवे नमामि तं दण्डधरं यशशास्ता सर्वजीवनं। विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। स विब्रह्मणिष्ठो यः संयमी सन्देव महादेव तपः जीवनं कर्मफलदः तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनं क्लेशदो नित्यं पुण्यमित्रं नमाम्यहम्। यज्जन्म ब्राह्मणोंशेन ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परमं ब्रह्म तमीशं प्रणमाम्यहम्। यमाष्टकमिदं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् विमुच्यते। तपसा धर्ममाराध्य पयहारे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य दक्षिणः अतो यन्नाम शमनम् इति तं प्रणमाम्यहम्। येनानन्तश्चक्रतो विश्वे सर्वेषां जीविनां परं कर्मानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्डय पापिनं शुद्धिहेतवे नमामि तं दण्डधरं यशशास्ता सर्वजीवनं। विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। स विब्रह्मणिष्ठो यः संयमी सन्देव महादेव तपः जीवनं कर्मफलदः तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनं क्लेशदो नित्यं पुण्यमित्रं नमाम्यहम्। यज्जन्म ब्राह्मणोंशेन ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परमं ब्रह्म तमीशं प्रणमाम्यहम्। यमाष्टकमिदं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् विमुच्यते। तपसा धर्ममाराध्य पयहारे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य दक्षिणः अतो यन्नाम शमनम् इति तं प्रणमाम्यहम्। येनानन्तश्चक्रतो विश्वे सर्वेषां जीविनां परं कर्मानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्डय पापिनं शुद्धिहेतवे नमामि तं दण्डधरं यशशास्ता सर्वजीवनं। विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। स विब्रह्मणिष्ठो यः संयमी सन्देव महादेव तपः जीवनं कर्मफलदः तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनं क्लेशदो नित्यं पुण्यमित्रं नमाम्यहम्। यज्जन्म ब्राह्मणोंशेन ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परमं ब्रह्म तमीशं प्रणमाम्यहम्। यमाष्टकमिदं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् विमुच्यते। तपसा धर्ममाराध्य पयहारे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु
यस्य सर्वस्य दक्षिणः अतो यन्नाम शमनम् इति तं प्रणमाम्यहम्। येनानन्तश्च कृतो विश्वे सर्वेषां जीविनां परं कर्मानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्डय पापिनं शुद्धिहेतवे नमामि तं दण्डधरं यशशास्ता सर्वजीवनं। विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। स विब्रह्मणिष्ठो यः संयमी सन्देव महादेव तपः जीवनं कर्मफलदः तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनं क्लेशदो नित्यं पुण्यमित्रं नमाम्यहम्। यज्जन्म ब्राह्मणोंशेन ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परमं ब्रह्म तमीशं प्रणमाम्यहम्। यमाष्टकमिदं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् विमुच्यते। तपसा धर्ममाराध्य पयहारे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य दक्षिणः अतो यन्नाम शमनम् इति तं प्रणमाम्यहम्। येनानन्तश्च कृतो विश्वे सर्वेषां जीविनां परं कर्मानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्डय पापिनं शुद्धिहेतवे नमामि तं दण्डधरं यशशास्ता सर्वजीवनं। विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। स विब्रह्मणिष्ठो यः संयमी सन्देव महादेव तपः जीवनं कर्मफलदः तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनं क्लेशदो नित्यं पुण्यमित्रं नमाम्यहम्। यज्जन्म ब्राह्मणोंशेन ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परमं ब्रह्म तमीशं प्रणमाम्यहम्। यमाष्टकमिदं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् विमुच्यते। तपसा धर्ममाराध्य पयहारे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य दक्षिणः अतो यन्नाम शमनम् इति तं प्रणमाम्यहम्। येनानन्तश्च कृतो विश्वे सर्वेषां जीविनां परं कर्मानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्डय पापिनं शुद्धिहेतवे नमामि तं दण्डधरं यशशास्ता सर्वजीवनं। विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। स विब्रह्मणिष्ठो यः संयमी सन्देव महादेव तपः जीवनं कर्मफलदः तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनं क्लेशदो नित्यं पुण्यमित्रं नमाम्यहम्। यज्जन्म ब्राह्मणोंशेन ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परमं ब्रह्म तमीशं प्रणमाम्यहम्। यमाष्टकमिदं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात् विमुच्यते। श्रीयमाष्टकम् श्रीयमार्पणमस्तु। ॐ श्रीयमाय नमः।